परमात्मने नमः। यस्य सन्मात्रेण जन्म संसारे बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तरं पुनरेवाभ्यभाषत। युधिष्ठिरोवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्य मानवाश्वं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवे अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः शततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमप्ययम् ध्यायन् स्तुवन्मस्यस्य यजमानस्तमेव च। अनादिनं विश्वं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यो परायणः। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो पिता। यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौराणि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वशालो भूतभव्यभवत्प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वशिवस्थाणुर्भूतादिनिरव्ययः। शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो परप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्टो ध्रुवः। ग्राह्यो शाश्वतः कृष्णो लोहिताक्षः प्रवर्धनः। प्रभुस्तुतिगुग्धाम पवित्रं मङ्गलं धनम्। ईशानः प्राणदो प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतिरात्मवान्। सुरेशः शरणं सर्वविश्वरेतः प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वादिरच्युतः। विशाखर्वेयात्मा सर्वयोगविनिश्रितः। वसुर्वसुमनः सत्यः समात्मा संविदा समाः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभुर्विश्वयोनिः शुचिस्रवः। अमृतशास्त्रस्ताणुर्वरारो महातपः। सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविद्यांगो वेदांगो वेदविद्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दष्टश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहर्षोर्जगदादिजः। अनयो विजयो जेता विश्वयोनिः पुनर्वसुः।
उपेन्द्रो वामनः प्रांशुरमोघ शुचिर्जितः अतीन्द्रः संघः सर्गो धृतात्मा नियमो यमः वेदो वेद्यः सदा योगी वीरः माधवो मधो अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादुतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महाधृधिक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्मदनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विसुरात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः सर्वी वाचस्पतिरुदारधिः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षो सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वहनी धरणिणो धरणीधरः सुप्रसादः सुसन्नात्मा विश्वदृग् विश्वविभुः सत्कर्ता सत्कृतो साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्ट गच्छसि सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धि साधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तो सुदिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसतो वसो नैकरूपो बृहद्रूपः सुविशिष्टः प्रकाशनः ओजस्तेजो धुतिधर प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्तश्चन्द्रासुर्भास्कर दुतिः अमृतासुद्भो भानो ससबिन्दुः सुरेश्वरः औषधं जगदासेतो सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभो युगादिगतिगावर्तो नेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो वसिष्ठ शिष्टेश शिखण्डी नहुषो वृषः क्रोधः क्रोधकर्ता विश्वबाहुर्महीधरः अच्युतो प्रतितो प्राणः प्राणो वासवानुजः अपां वीरधिष्ठान प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो दूर्यो वर्धो वायुवाहनः वासुदेवो बृहद्दामो रादिदेवो पुरन्दरः अशोकस्तानस्तानो शूरः शौर्यजनेश्वरः अनुकूलः सदावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभेद महरुद्रवृन्दो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षण्यो लक्ष्मीवांशमितिञ्जयः वीक्षणो रोहितो मार्गो हेतुर्दामोदरः स महीधरो महाभागो वेगवान् मितासनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः सस्तानः स्थानो ध्रुवः परर्धि परमस्पष्टः तुष्टः पुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषो प्राणः प्राणदः प्रणवः प्रभुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्हृदक्षता ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारो प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्वीणस्तविष्टो भूधर्गोपो महामकः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञैज्यो महेज्यश्च क्रतुशत्रुं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुखोर्जुः मनोहारो जगद्क्रोधो वीरबाहुर्विदारणः
स्वमनोषो व्यापी नेकात्मानेक कर्मकृत् वत्सरो वत्सो वस्ति रत्नगर्भो धनेश्वरः धर्मगुप्तधर्मी सत्सधर्मक्षरान् अविज्ञाता सहस्रान् सुरविधाता कृतलक्षणः गर्भस्थनेमि सत्त्वस्व श्रियो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवद्गुरुः उत्तरो गोपतिरोक्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपिन्दो भूरि दक्षिणः सोमो मृतपो सोम पुरुजित पुरुषोत्तमः विनयो जय सत्सन्दो दासारो सात्वाम्पति जीवो विनिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरन्तात्मा मोहोदधिशयोऽन्तकः अजो महार स्वाभाव्यो जिता मित्रप्रमोदनः आनन्दो नन्दनो नन्द सद्धर्मत्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपते त्रिपदस्थितः दक्षो महासंगो कृतान्तकात् महावराहो गोविंद श्रेणो कनकांगदी गुह्यो कवीरो गहनो गुप्तचक्रगदाधरः वेदासांगोचितो कृष्णो दृढो संकर्षोच्युतः वरुणो वारुणो वृक्ष पुष्टाक्षो महामनः भगवान् भगवानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहस्रगतिसत्तमः सुधन्वा खण्डवर्षो दारुणो द्रविडप्रदः दिवस्पर्शर्वद्व्यासो वाचस्पतिर्यो निज त्रिसामा सामो सामो निर्वाणं भेषजं विसक् संन्यासकर्क्षमो शान्तो निष्ठा शान्तिपरायणो शुभांगो शान्तो सष्टा कुमुदो कुलेशया गोहितो गोपतिर्गोप्ता वृषभासो वृषप्रियः अनुवर्ती निवृत्तात्मा संक्षेप्ता क्षेमगत् शिवा श्रीवत्सवक्षा श्रीवासो श्रीपति श्रीमतामरः श्रीधर श्रीसो श्रीनिवास श्रीदे श्रीवामनः श्रीधर श्रीकर श्रेय श्रीमालोकत्रयास्य स्वक्ष संवर्षानंदो नंदिर ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्कीर्तिश्चिन् संशयः उदीर्ण सर्वचक्षुरनीशो शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोको शोकनाशनः अर्चिष्मानस्तो कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरुद्धः प्रद्युम्नो मित्रविक्रमः कालनेमि हादीरः सौरि सूर्यजनेश्वरः लोकात्मा लोकेशो केशवो केशिः हरिः कामदेवो कामपालः कामी कान्तः कृतागमः अनिर्देशपरविष्णो वीरोऽनन्तो धनञ्जय ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिय महाकर्मो महाकर्मा महातेजा महोरगा महाकटुर्महायज्वा महायज्ञो महाहवी स्तव्य स्तव प्रिय स्तोत्रम स्तुति स्तोतारण प्रिय पूर्णः पूर्यता पुण्य पुण्य कीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सद्गति सत्ता सद्भूति सत्यपरायणः सूरसेनो यदुशेष सन्निवास स्वयामुनः भूतावासो वासुदेवो सर्वासुनयो नरः दर्पः दर्पो दर्पो दुर्दोधा पराजितः विश्वमूर्तिर्महामूर्ति दीप्तिमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सतमूर्ति सताननः एको नेको सौगो किं यद तत्पदनुत्तमा लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्ण हेमांगो रंगाचंदनांगदी वीरः विषमो शून्यो धृतासीचलस्सः आमानि मान्दो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधो धन्यो सत्यमेधाधराधरः तेजो वर्षो दुधिरो सर्वशस्त्रवृताम्बरः प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहो चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेद विवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरितक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगो सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः
नमः उद्भव सुंदरो सुंदो रत्ननाभो सुलोचनः अर्को वाजसो संगी जयंत सर्वविजयी सुवर्णबिन्दुरक्षेभ्यो सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदो कुन्द्रो कुन्द पर्जन्यो पावनो निलः अमृतासो मृतवपो सर्वज्ञ सर्वतोमुखः सुलभो सुमृतो सिद्धो सतुजिच्युतापनः नेघ्रो दुदुम्बरो तत्सर्वान्द्रसूदनः सहस्रार्ति सप्तजीवो सप्तेता सप्तवाहनः अमूर्तिरन्घ्यो चिन्तो भयकद्भयनाशनः अगुणबृहत्स्थूलो गुणभिर्निर्गुणो महान् अर्धतो सुतो साशो प्रागवंशो वंशवर्धनः भारतभूतिको योगी योगी स सर्वकामदः आश्रमो श्रमो शामो सुवर्णो वायुवाहनो धनुर्धरो धनुर्वेदो दण्डो दमयता दमः अपराजितो सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विको सत्य सत्य धर्मपरायणः अभिप्रायः प्रियाहोय प्रियकृतप्रीतिवर्धनः विहासकदृज्योति सुरुचित हुद्भो विवो रविर्विरोचनः सूर्य सवितार विरोचनः अनन्तो हुद्भो भोक्ता सुखदो नेकृजोग्रजः अनिर्विण्णः सामर्षि लोकाधिष्ठानमद्भुतः सनातो सनातन्तमः कपिलो कपिलप्ययो स्वस्तिः स्वस्ति स्वस्ति भुक् स्वस्ति लक्ष्मणः रुद्रः कुण्डली चक्रे विक्रमे चिदुःशासनः सप्ताधिको सप्तशः शिशिरो सर्वरीकरः अक्रूरः पेषणो दक्षो दक्षिणो शमिणाम्बरः विद्युत्तमो वीद्भयो पूर्णसवर्णकीर्तनो उत्तारो दुष्कृतिः पूर्णो दुःस्वप्ननाशनो विहारक्षणो सन्तो जीवनो पर्वस्थितो अनन्तरूपो अनन्तश्रीचित्तमन्युर्भयापः चतुरस्रो वीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भो लक्ष्मी सुविदो रुचिराङ्गदा जन्नो जन्मादिर्भीमो भीमपराक्रमः आधारनिर्योधाता पुष्पहास प्रजागरः ऊर्ध्वोऽस्ताचारो प्राणो प्रणवः प्रणो प्रमाणं प्राणनीलः प्राणवत् प्राणजीवनो तत्त्वं तत्त्वदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः सुरस्तारो सविता प्रपितामहः यज्ञो यज्ञज्वा यज्ञाङ्गो यज्ञवाहनो यज्ञभिर्यज्ञत्री यज्ञभुग्यज्ञसाधनो यज्ञान्तगद्यज्ञयो मन्नमन्नादेव च आत्मयोनि स्वयं जातो वेगानो सामगायनो देवकी नन्दनो सष्टा चितिशो पापनाशनो संकबन्नन्दकी चक्रे सारगधन्वा गदाधरो रथाङ्गपाणि रक्षेभ्यो सर्वप्रणायितो ओम नमो इति तीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं यैदां शृणुया नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्यात् किञ्चित् सोमुद्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रिय विजयी भवेत् वैश्यो धन समृद्ध्य शाश्वतो सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मो अर्थार्थी चार्थमाप्नुयात् कामान् प्राप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् श्रोताय सुतद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रीतेत् यसा प्राप्नोति विपुलं ज्ञाति प्राध्यानमेव च अचलां सेवाप्नोति सेवाप्नोति उत्तमां क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भक्तरोगो दुर्दिमान् बलरूपुणान्वितः रोगार्तो मुच्यते रोगात् वृद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तो मुच्येतापन्नापदः दुर्गाणेति तदत्यासो पुरुषो पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवपरायणः सर्वपापशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां समं विद्यते जन्म मृत्यु जरा व्याधि भयं नैव विजायते इदं स्तोमदीयानो श्रद्धा भक्ति समन्वितो विजेतात्म सुख शांति सीदति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे खं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विद्धानि महात्मनः ससुरासुर गन्धर्वं शयचोरराक्षसां जगद्वसे वर्तुलेदं कृष्णश्चराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं दति वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमान् आचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रवरच्युत ऋषय पितरो देवा
महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणो द्वम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णु महद्भूतं पृथक् भूतान्येकशः त्रिलोकानां व्याभूतात्मा भुङ्क्ते विश्वभुगभ्यो इदं विश्वं भगवतो विष्णुव्यासेन प्रकीर्तं पठेद्य चेत्पुरुषः से प्राप्तं सुखानि च विश्वे सर्वजं देवं जगतः प्रवाप्य भजन्ते पुष्कलाक्षं ते याति पराभवम्